इदानीं वयं व्यञ्जनान्तर्गतानां स्पर्शवर्णानां विषये आलोचयिष्यामः। कादयो मावसनाः स्पर्शाः इति कथ्यते। एतेषां वर्णानां संख्या 25 अस्ति। एते पञ्चसु वर्गेषु विभक्ताः सन्ति। उच्चारणसमये जिह्वा मुखस्य विभिन्नस्थानानां स्पर्शं करोति, अतः एते स्पर्शाः इति उच्यन्ते। तत्रादौ कवर्गान्तर्गतानां पञ्चवर्णानां विषये आलोचनां करिष्यामः। तत्र क कमलम् अतीव सुन्दरमस्ति। तत्र कवर्गान्तर्गतः द्वितीयः वर्णः भवति ख। खगः वृक्षे सदा वसति। अनन्तरं तृतीयः वर्णः भवति ग। गजः वने मन्दं चलति। कवर्गान्तर्गतः चतुर्थः वर्णः भवति घ। घटः शीतलजलेन पूर्णः अस्ति। तत्र कवर्गान्तर्गतः अन्तिमवर्णः भवति ङ। शङ्खः अतीव पवित्रः भवति। वस्तुतः एते कवर्गान्तर्गताः पञ्चवर्णाः कण्ठ्यवर्णाः इति कथ्यन्ते। वस्तुतः एतेषां वर्णानाम् उच्चारणस्थानमेव कण्ठः इति भवति। इदानीं च वर्गान्तर्गतानां पञ्चवर्णानाम् आलोचनां करिष्यामः। तत्र आदौ च। चक्रं मार्गे वेगेन भ्रमति। द्वितीयः भवति छ। छत्रं वर्षातः अस्मान् रक्षति। च वर्गान्तर्गतः तृतीयः वर्णः भवति ज। जीवनस्य आधारः जलमस्ति। च वर्गान्तर्गतः चतुर्थः वर्णः भवति झ। झषः जले तरति। च वर्गान्तर्गतः पञ्चमवर्णः भवति य। खगस्य चञ्चूः अतीव तीक्ष्णा। एते च वर्गीयपञ्चवर्णाः तालव्यवर्णाः इति कथ्यन्ते, यतो हि एतेषां वर्णानाम् उच्चारणस्थानं भवति तालुः। तत्र ट वर्गीयवर्णानाम् आलोचनं करिष्यामः। आदौ ट। टङ्कणयन्त्रं तत्र वर्तते। ट वर्गान्तर्गतः द्वितीयः वर्णः भवति ठ। ठक्कुरः भक्तैः सदा पूज्यते। तत्र तृतीयः ट वर्गीयवर्णः भवति ड। शिवस्य डमरुः तत्र अस्ति। चतुर्थः ट वर्गीयवर्णः भवति ढ। प्रौढः जनः मार्गं दर्शयति। अन्तिम ट वर्गीयवर्णः भवति ण। बाणः धनुषः वेगेन निर्गच्छति। एते ट वर्गीयवर्णाः मूर्धन्यवर्णाः इति कथ्यन्ते। वस्तुतः एतेषां वर्णानाम् उच्चारणस्थानं मूर्धा भवति। इदानीं चतुर्थः वर्गः त वर्गः। अधुना त वर्गीयपञ्चवर्णानां विषये आलोचनां करिष्यामः। तत्र प्रथमः वर्णः भवति त। तरुः फलानि ददाति। अनन्तरं द्वितीयः त वर्गीयः वर्णः भवति थ। एषः दुर्गमः पथः न अस्ति। तृतीयः त वर्गीयवर्णः भवति द। बालकः दर्पणे मुखं पश्यति। चतुर्थः त वर्गीयवर्णः भवति ध। इदं सुदृढं धनुः अस्ति। त वर्गीयः अन्तिमवर्णः भवति न। नदी पर्वतात् वहति। एते त वर्गीयवर्णाः दन्त्यवर्णाः इति कथ्यन्ते, यतो हि दन्ताः एव एतेषां वर्णानाम् उच्चारणस्थानं भवति। इदानीं पवर्गीयपञ्चवर्णानाम् आलोचनां करिष्यामः। तत्र पवर्गीयः प्रथमः वर्णः भवति प इति।
वृक्षात् पत्रं पतति। पवर्गीयः द्वितीयः वर्णः भवति फ। एतानि मधुराणि फलानि सन्ति। अनन्तरं तृतीयः पवर्गीयवर्णः भवति ब। बालकः मन्दिरे अस्ति। चतुर्थः पवर्गीयः वर्णः भवति भ। भल्लुकः मधु खादति। पवर्गीयः अन्तिमः वर्णः भवति म। मयूरः राष्ट्रियपक्षी अस्ति। एते पवर्गीयवर्णाः ओष्ठ्यवर्णाः इति कथ्यन्ते। वस्तुतः एतेषां वर्णानाम् उच्चारणस्थानम् ओष्ठौ भवतः। Please do like, comment and share this video to help Sanskrit lovers.